पुरुषं वि पुरुषं विपुरुषं पुरुषं व्यदधुरदधुरविपुरुषं पुरुषं व्यदधुः व्यदधुरदधुरविव्यदधुः कतिधा कोतिधा दधुरविव्यदधुः कतिधा दधुः कतिधा कोतिधा दधुरदधुः कतिधा विविकोतिधा दधुरदधुः कतिधा वि कतिधा विविकोतिधा कोतिधा व्योकल्पयन् कल्पयन् विकोतिधा कोतिधा व्योकल्पयन् व्योकल्पयन् कल्पयन् विव्योकल्पयन् कल्पयन् नित्योकल्पयन् मुखं किं मुखं किमस्यास्य किं मुखं किमस्य किमस्यास्य किमस्य कौकावस्य किमस्य कस्य कौकावस्यास्य कौ बाहु कावस्यास्य कौ बाहु कौ बाहु कौ बाहु कौ बाहु कौ बाहु का ऊरू कौ बाहु का ऊरू बाहु इति बाहु का ऊरू कौ का ऊरू पादौ पादा ऊरू कौ का ऊरू पादौ पादा ऊरू पादा उच्यते पादा ऊरू पादा उच्यते ऊरू इत्युरू पादा उच्यते पादौ पादा उच्यते इत्युच्यते ब्राह्मणोऽस्यास्य ब्राह्मणोऽस्य मुखमस्य ब्राह्मणोऽस्य मुखम् अस्य मुखमस्यास्य मुखमासीत् मुखमासीत् बाहु आसीत् मुखमासीत् बाहु आसीत् बाहु आसीत् बाहु राजन्यो बाहु आसीत् बाहु राजन्याः बाहु राजन्यो बाहु राजन्यः कृतः राजन्यो बाहु राजन्यः कृतः बाहु इति बाहु राजन्यः कृतः कृतो राजन्यो कृतः कृत इति कृतः ऊरू तदस्यास्य तदूरू तदस्य ऊरू इत्यूरू तदस्यास्य तस्य यद्यदस्यास्य यद्वैश्यो यदस्यास्य यद्वैश्याः यद्वैश्यो यद्यद्वैश्यः पद्भ्यां वैश्यो यद्यद्वैश्यः पद्भ्यां वैश्यः वैश्यो वैश्यः पद्भ्यां शूद्रः पद्भ्यां वैश्यो वैश्यः पद्भ्यां शूद्रः पद्भ्यां शूद्रः पद्भ्यां शूद्रो जायत शूद्रः पद्भ्यां शूद्रो अजायत पद्भ्यामिति पद्भ्यां शूद्रो जायत शूद्रो अजायत अजायतेत्यजायत चंद्रमा मनसश्चंद्रमा मनसो जातो मनसश्चंद्रमा मनसो जातः मनसो जातो मनसो जातश्चक्षोश्चक्षोर्जातो मनसो जातश्चक्षोः जातश्चक्षोर्जातो जातश्चक्षोः सूर्यश्चक्षोर्जातो जातश्चक्षोः सूर्याः चक्षुः सूर्यश्चक्षुः सूर्यो अजायत सूर्यश्चक्षुः सूर्यो अजायत सूर्यो अजायत अजायतेत्यजायत मुखादिन्द्रो मुखादिन्द्रश्चेन्द्रो मुखादिन्द्रश्च इंद्रश्चेन्द्र इंद्रश्चाग्निश्चेन्द्र इंद्रश्चाग्निः अग्निश्च अग्निश्च प्राणाच्चाग्निरग्निश्च प्राणात् च प्राणात् वायुर्वायुः प्राणाच्च प्राणात् वायुः प्राणाद्वायुर्वायुः प्राणात्
वायुरो जायत जायत वायुः प्राणात् प्राणात् वायुरो जायत वायुरो जायत जायत वायुर्वायुरो जायत अजायतेऽजायत नाभ्या आसीदासीन्नाभ्या नाभ्या आसीदन्तरिक्षमन्तरिक्षमासीन्नाभ्या नाभ्या आसीदन्तरिक्षम् आसीदन्तरिक्षमन्तरिक्षमासीदासीदन्तरिक्षं शीर्ष्णोऽन्तरिक्षमासीदासीदन्तरिक्षं शीर्षः अंतरिक्षं शीर्ष्णः शीर्ष्णोऽन्तरिक्षमन्तरिक्षं शीर्ष्णोद्यौर्द्यौः शीर्ष्णोऽन्तरिक्षमन्तरिक्षं शीर्ष्णोद्यौः शीर्ष्णोद्यौर्द्यौः शीर्ष्णः शीर्ष्णोद्यौः संसन्द्यौः शीर्ष्णः शीर्ष्णोद्यौः द्यौः संसन्द्यौर्द्यौः समवर्तता वर्तत सन्द्यौर्द्यौः समवर्तता समवर्तता वर्तत समवर्तता वर्ततेत्यवर्तता पद्भ्यां भूमिर्भूमिः पद्भ्यां भूमिर्दिशो दिशो भूमिः पद्भ्यां भूमिर्दिशाः पद्भ्यामिति पद्भ्यां भूमिर्दिशो दिशो भूमिर्भूमिर्दिशः श्रोत्रात् श्रोत्राद्दिशो भूमिर्भूमिर्दिशः श्रोत्रात् दिशः श्रोत्रात् श्रोत्रात् दिशो दिशः श्रोत्रात् तथा तथा श्रोत्रात् दिशो दिशः श्रोत्रात् तथा श्रोत्रात् तथा तथा श्रोत्रात् श्रोत्रात् तथा लोकान् लोकांस्तथा श्रोत्रात् श्रोत्रात् तथा लोकान् तथा लोकान् लोकांस्तथा तथा लोकान् कल्पयन् कल्पयन् लोकांस्तथा तथा लोकाम् अकल्पयन् लोकाम् अकल्पयन् कल्पयन् लोकान् लोकाम् अकल्पयन् अकल्पयन्नित्यकल्पयन् सप्तास्यास्य सप्त सप्तास्यासन्नासन्नस्य सप्त सप्तास्यासन् अस्यासन्नासन्नस्यास्यासन् परिधयः परिधयो आसन्नस्यास्यासन् परिधयाः आसन् परिधयः परिधयो आसन्नासन् परिधयस्त्रिस्त्रिः परिधयो आसन्नासन् परिधयस्त्रिः परिधयस्त्रिस्त्रिः परिधयः परिधयस्त्रिः सप्त सप्तत्रिः परिधयः परिधयस्त्रिः सप्त परिधय इति परिधयाः त्रिः सप्त सप्तत्रिस्त्रिः सप्त समिधः समिधः सप्तत्रिस्त्रिः सप्त समिधाः सप्त समिधः समिधः सप्त सप्त समिधः कृताः कृताः समिधः सप्त सप्त समिधः कृताः समिधः कृताः कृताः समिधः समिधः कृताः समिध इति सम्मोहिताः कृता इति कृताः देवा यद्यद्देवा देवा यद्यज्ञे यज्ञे यद्देवा देवा यद्यज्ञम् यद्यज्ञे यज्ञे यद्यद्यज्ञन्तन्वानास्तन्वाना यज्ञे यद्यद्यज्ञन्तन्वानाः यज्ञन्तन्वानास्तन्वाना यज्ञे यज्ञन्तन्वाना अबध्नन्नबध्नौ स्तन्वाना यज्ञे यज्ञन्तन्वाना अबध्नन् तन्वाना अबध्नन्नबध्नौ स्तन्वाना स्तन्वाना अबध्नन् पुरुषं पुरुषमबध्नौ स्तन्वाना स्तन्वाना अबध्नन् पुरुषम् अबध्नन् पुरुषं पुरुषमबध्नन्नबध्नन् पुरुषं पशुं पशुं पुरुषमबध्नन्नबध्नन् पुरुषं पशुं पुरुषं पशुं पशुं पुरुषं पुरुषं पशुं पशुमिति पशुं यज्ञेन यज्ञै यज्ञै यज्ञेन यज्ञेन यज्ञमो यजन्ता यजन्त यज्ञै यज्ञेन यज्ञेन यज्ञमो यजन्ता यज्ञमो यजन्ता यजन्त यज्ञै यज्ञमो यजन्त देवा देवा यजन्त यज्ञै यज्ञमो यजन्त देवाः अयजन्त देवा देवा यजन्ता यजन्त देवासानि तानि देवा यजन्ता यजन्त देवासानि देवास्तानि तानि देवा देवास्तानि धर्माणि धर्माणि तानि देवा देवास्तानि धर्माणि तानि धर्माणि धर्माणि तानि तानि धर्माणि प्रथमानि प्रथमानि धर्माणि तानि तानि धर्माणि प्रथमानि धर्माणि प्रथमानि प्रथमानि धर्माणि धर्माणि प्रथमान्यासन्नासन् प्रथमानि धर्माणि धर्माणि प्रथमानि
प्रथमान्यासन् प्रथमान्यासन्नासन् प्रथमानि प्रथमान्यासन् आसन् नित्यासन् देहो हते ते हनाकन्नाकं हते ते हनाकं हनाकन्नाकं हनाकं महिमानो महिमानो नाकं हनाकं महिमानाः नाकं महिमानो महिमानो नाकन्नाकं महिमानः सचन्द सचन्द महिमानो नाकन्नाकं महिमानः सचन्द महिमानः सचन्द सचन्द महिमानो महिमानः सचन्द यत्र यत्र सचन्द महिमानो महिमानः सचन्द यत्र सचन्द यत्र यत्र सचन्द सचन्द यत्र पूर्वे पूर्वे यत्र सचन्द सचन्द यत्र पूर्वे यत्र पूर्वे पूर्वे यत्र यत्र पूर्वे साध्याः साध्याः पूर्वे यत्र यत्र पूर्वे साध्याः पूर्वे साध्याः साध्याः पूर्वे पूर्वे साध्याः सन्धि सन्धि साध्याः पूर्वे पूर्वे साध्याः सन्धि साध्याः सन्ति सन्ति साध्याः साध्याः सन्ति देवा देवाः सन्ति साध्याः साध्याः सन्ति देवाः सन्ति देवा देवाः सन्ति सन्ति देवाः देवा इति देवाः